श्रीराम रक्षा स्तोत्रम्। ओम अस्य श्री राम रक्षा स्तोत्र मंत्रस्य बुधकौशिक ऋषिः श्री सीतारामचंद्रो देवता अनुष्टुप् छन्दः सीता शक्तिः श्रीमद् हनुमान कीलकम् श्रीरामचंद्र प्रीत्यर्थे राम रक्षा स्तोत्र जपे विनियोगः। ध्यायेदाजानबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासुवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिल्लोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरजटामण्डनं रामचन्द्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं शासेतूर्णधनुर्बाणपाणिं नक्तञ्चरान्तकम् स्वलीलया जगत्रातुरमाविर्भूतमजं विभुं राम रक्षां पठे प्राज्ञः पापघ्निं सर्वकामदां शिरो मे राघवः पातो भाल दशरथात्मजः कौसल्येयो दृशो पातो विश्वामित्रः प्रियः श्रुति घ्राणं पातो मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातो कंठं भरतवन्दितः स्कन्धो दिव्यायुधः पातो भुजो भग्ने सकारमुखः करो सीतापतिः पातो हृदयं जामदग्निजित् मध्यं पातो खरध्वंसे नाभिं जाम्यवदाश्रयः सुग्रीवेशः कटे पातो शक्तिनी हनुमत्प्रभुः उरुरघुत्तमः पातो रक्षः कुलविनाशकृत् जानुनिषेधकृत् पातो जङ्घे दशमुखान्तकः पादो विभीषणः श्रीदः पादो रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृते पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारणच्छद्मचारिणः न दृष्टुमपि शस्ताक्षे रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैः भुक्तिं मुक्तिं च विन्दति जगज्जयत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कलवीक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः तरुणो रूपसम्पन्नो सुकुमारो महाबलौ पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तो तापसौ ब्रह्मचारिणौ पुत्रौ दशरथश्चैतो भ्रातरौ रामलक्ष्मणौ शरण्यो सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मताम् रक्षः कुलनिहन्तारो त्रायितां नो रघुत्तमौ आत्मसज्जधनुषा विषस्पृशा वक्ष्या शुङ्गनिसङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणा वग्रतः पदि सदैव गच्छताम् सन्नद्धः कवचे खड्गे चापबाणधरो युवा गच्छन् मनोरथो यस्माकं रामः पादु सलक्ष्मणः रामो दाशरथिः सूरो लक्ष्मणानुचरो बले काकुत्सः पुरुषः पूर्णा कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेय पराक्रमः
इत्येतान् जपन् नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ते नामभिर्दिव्यैर्नते संसारिणो नरा रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायापतये नमः श्रीराम राम रघुनंदन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकरकस राम राम श्रीराम राम शरणं भव राम राम श्रीरामचंद्र चरणौ मनसा स्मरामि श्रीरामचंद्र चरणौ वससा गृह्णामि श्रीरामचंद्र चरणौ शिरसा नमामि श्रीरामचंद्र चरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचंद्रः स्वामी रामो मत्सखा रामचंद्रः सर्वस्वं मे रामचंद्रो दयालुर्नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतुर्मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानां मर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाव्यहता निशाचरचमो रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्री हनुमते स्तोत्रम् ओम अस्य श्री हनुमते स्तोत्र महामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः हनुमान देवता मम शत्रुमुख स्तंभनार्थे सर्वकार्य सिद्ध्यर्थे च जपे विनियोगः चंद्राभं चरणारविन्दयुगलं कौपेन मोञ्जीधरं नाभ्यां वैकटसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जलमथो हारावली कुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे ओम नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा आपन्नाखिललोकार्ते हारिणे श्री हनुमते अकस्मदागतोत्पातनाशनाय नमोऽस्तुते सीताभियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारिन्नाञ्जनेय नमोऽस्तुते आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां राम प्राणात्मने नमः संसारसागरावर्ता गदसम्भ्रान्तचेतसां
शरणागतमर्त्यानां शरण्याय नमोऽस्तुते। राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्रा चोरभीषणकानने महाभये अग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनाः सुधाम् अर्धसिद्धे यशः कामान् प्राप्नुवन्ते न संशयः। कारागृहे प्रयाणे च संग्रामे देश विपल्लवे ये स्मरन्ति हनुमन्तां तेषां सन्ति न आपदः। वज्रदेहाय कालाग्ने रुद्रायामित तेजसे नमः। प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्तंभनायास्मै नमः श्रीरुद्रमूर्तये। जपत्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं विभीषणकृतं स्तोत्रं यः पठेत् प्रियतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। चरितं रघुनाथस्य सदकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं शासेतोर्धनुर्बाणपाणिं नक्तञ्चरान्तकं स्वलीलया जगत्रातुर्माविर्भूतमजं विभुम् राम रक्षां पठे प्राज्ञः पापघ्निं सर्वकामदां शिरो मे राघवः पातो भाल दशरथात्मजः कौसल्येयो दृशो पातो विश्वामित्रः प्रियः श्रुति घ्राणं पातो मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातो कंठं भरतवन्दितः स्कंधो दिव्यायुधः पातो भुजो भगने सकारमुखः करो सीतापतिः पातो हृदयं जामदग्निजित् मध्यं पातो खरध्वंसे नाभिं जाम्यवदाश्रयः सुग्रीवेशः कटे पातो शक्तिनी हनुमत्प्रभुः उरुरघुत्तमः पातो रक्षः कुलविनाशकृत् जानुनेसेतु कृत्पातो जंघे दशमुखान्तकः पादो विभीषणः श्रीदः पादो रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृते पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारणच्छद्मचारिणः न दृष्टुमविशस्ताक्षे रक्षितां रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैः भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कलवीक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः तरुणो रूपसम्पन्नो सुकुमारो महाबलौ पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तो तापसौ ब्रह्मचारिणौ पुत्रौ दशरथश्चैतो भ्रातरौ रामलक्ष्मणौ शरण्यो सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षः कुलनिहन्तारौ त्रायितां नो रघुत्तमौ आत्मसज्जधनुषा विशस्पृशा वक्ष्या शुङ्गनिसङ्गसङ्गिनौ रक्षणाय मम राम लक्ष्मणा वग्रतः पदि सदैव गच्छताम् सन्नद्धः कवचे खड्गे चापबाणधरो युवा गच्छन् मनोरथो यस्माकं रामः पादु स लक्ष्मणः
रामो दाशरथिः सूरो लक्ष्मणानुचरो वरे काकुत्सः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेय पराक्रमः इत्येतान् जपन् नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ते नामभिर्दिव्यैर्नते संसारिणो नरा रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायापतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकरकस राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वससा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतुर्मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानां मर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनम् रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाव्यहता निशाचरचमो रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्री हनुमते स्तोत्रम् ओम अस्य श्री हनुमते स्तोत्र महामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः हनुमान देवता मम शत्रुमुख स्तंभनार्थे सर्वकार्य सिद्ध्यर्थे च जपे विनियोगः चंद्राभं चरणारविन्दयुगलं कौपेन मौञ्जीधरं नाभ्यां वैकटसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जलमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। ओम नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ते हारिणे श्री हनुमते अकस्मदागतोत्पातनाशनाय नमोऽस्तुते। सीताभियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारिन्नाञ्जनेय नमोऽस्तुते।
आदि व्याधि महामारी ग्रह पीडापहारिणे प्राणापहंत्रे दैत्यानां राम प्राणात्मने नमः। संसार सागरावर्ता गद संभ्रांत चेतसां शरणागत मर्त्यानां शरण्याय नमोस्तुते। राजद्वारे बिलद्वारे प्रवेशे भूतसंकुले गज सिंह महाव्याघ्र चोर भीषण कानने महाभये अग्निसंस्थाने शत्रुसंग समाश्रिते शरणागत मर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जना सुदाम् अर्धसिद्धे यशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देश विपल्लवे ये स्मरन्ति हनुमन्तां तेषां सन्ति न आपदः। वज्रदेहाय कालाग्ने रुद्रायामित तेजसे नमः। प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्य महादर्प दलनाय महात्मने ब्रह्मास्तंभनायास्मै नमः श्रीरुद्रमूर्तये। जपत्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं विभीषण कृतं स्तोत्रं यः पठेत् प्रियतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। चरितं रघुनाथस्य सदकोटि प्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं शासेतूर्णधनुर्बाण पाणिं नक्ताञ्चरान्तकं स्वलीलया जगत्रातुर्माविर्भूतमजं विभुं राम रक्षां पठे प्राज्ञः पापघ्निं सर्वकामदाम् शिरो मे राघवः पातो भाल दशरथात्मजः कौसल्येयो दृशो पातो विश्वामित्रः प्रियः श्रुति घ्राणं पातो मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातो कंठं भरतवन्दितः स्कन्धो दिव्यायुधः पातो भुजो भग्ने सकारमुखः करो सीतापतिः पातो हृदयं जामदग्निजित् मध्यं पातु खरध्वंसे नाभिं जाम्यवदाश्रयः सुग्रीवेशः कटे पातो शक्तिनी हनुमत्प्रभुः उरु रघुत्तमः पातो रक्षः कुलविनाशकृत् जानुनिषेधकृत् पातो जङ्घे दशमुखान्तकः पादो विभीषणः श्रीदः पादो रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृते पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारणच्छद्मचारिणः न दृष्टुमपि शस्ताक्षे रक्षितां रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैः भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कंठे धारयेत् तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कलवीक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः तरुणो रूपसम्पन्नो सुकुमारो महाबलौ पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तो तापसौ ब्रह्मचारिणौ पुत्रौ दशरथश्चैतो भ्रातरौ रामलक्ष्मणौ शरण्यो सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मताम् रक्षः कुलनिहन्तारौ त्रायितां नो रघुत्तमौ आत्मसज्जधनुषा विशस्पृशा वक्ष्या शुङ्गनिसङ्गसङ्गिनौ
रक्षणाय मम राम लक्ष्मण वग्रतः पदि सदैव गच्छताम् सन्नद्धः कवचे खड्गे चापबाणधरो युवा गच्छन् मनोरथो यस्माकं रामः पादु स लक्ष्मणः रामो दाशरथिः सूरो लक्ष्मणानुचरो बले काकुत्सः पुरुषः पूर्ण कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेय पराक्रमः इत्येतान् जपन् नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ते नामभिर्दिव्यैर्नते संसारिणो नरा रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायापतये नमः श्रीराम राम रघुनंदन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकरकस राम राम श्रीराम राम शरणं भव राम राम श्रीरामचंद्र चरणौ मनसा स्मरामि श्रीरामचंद्र चरणौ वससा गृणामि श्रीरामचंद्र चरणौ शिरसा नमामि श्रीरामचंद्र चरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचंद्रः स्वामी रामो मत्सखा रामचंद्रः सर्वस्वं मे रामचंद्रो दयालुर्नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतुर्मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भर्जनं भवबीजानां मर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाव्यहता निशाचरचमू रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्री हनुमते स्तोत्रम् ओम अस्य श्री हनुमते स्तोत्र महामंत्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः हनुमान देवता मम शत्रुमुख स्तंभनार्थे सर्वकार्य सिद्ध्यर्थे च जपे विनियोगः चंद्राभं चरणारविन्दयुगलं कौपेन मौञ्जीधरं नाभ्यां वैकटसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जलमथो हारावलीकुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। ओम नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तंभनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा।
आपन्नाखिल लोकार्ते हारिणे श्री हनुमते अकस्मदागतोत्पात नाशनाय नमोस्तुते सीताभियुक्त श्रीराम शोक दुःख भयापः तापत्रयस्य संहारिन्नाञ्जनेय नमोस्तुते आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां राम प्राणात्मने नमः संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोस्तुते राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभये अग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनाः सुधाम् अर्थसिद्धे यशः कामान् प्राप्नुवन्ति न संशयः कारागृहे प्रयाणे च संग्रामे देशविपल्लवे ये स्मरन्ति हनुमन्तां तेषां सन्ति न आपदः वज्रदेहाय कालाग्ने रुद्रायामित तेजसे नमः प्लवगसैन्यानां प्राणभूतात्मने नमः दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्तंभनायास्मै नमः श्रीरुद्रमूर्तये जपत्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं विभीषणकृतं स्तोत्रं यः पठेत् प्रियतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा चरितं रघुनाथस्य सदकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं शासेतोर्धनुर्बाणपाणिं नक्तञ्चरान्तकं स्वलीलया जगत्त्रातुर्माविर्भूतमजं विभुम् राम रक्षां पठे प्राज्ञः पापघ्निं सर्वकामदां शिरो मे राघवः पातो भाल दशरथात्मजः कौसल्येयो दृशो पातो विश्वामित्रः प्रियः श्रुति घ्राणं पातो मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातो कण्ठं भरतवन्दितः स्कन्धो दिव्यायुधः पातो भुजो भगने सकारमुखः करो सीतापतिः पातो हृदयं जामदग्निजित् मध्यं पातो खरध्वंसे नाभिं जाम्यवदाश्रयः सुग्रीवेशः कटे पातो शक्तिनी हनुमत्प्रभुः उरुरघुत्तमः पातो रक्षः कुलविनाशकृत् जानुनेसेतुकृत् पातो जङ्घे दशमुखान्तकः पादो विभीषणः श्रीदः पादो रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृते पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारणच्छद्मचारिणः न दृष्टुमपि शस्ताक्षे रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैः भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कलवीक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः तरुणो रूपसम्पन्नो सुकुमारो महाबलौ पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तो तापसौ ब्रह्मचारिणौ
पुत्रौ दशरथश्चैतो भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मताम् रक्षः कुलनिहन्तारौ त्रायितां नो रघुत्तमौ आत्मसज्ज धनुषा विषस्पृशा वक्ष्या शुङ्गनिसङ्गसङ्गिनौ रक्षणाय मम राम लक्ष्मणा वग्रतः पदि सदैव गच्छताम् सन्नद्धः कवचे खड्गे चापबाणधरो युवा गच्छन् मनोरथो यस्माकं रामः पादु स लक्ष्मणः रामो दाशरथिः सूरो लक्ष्मणानुचरो वरे काकुत्सः पुरुषः पूर्णा कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेय पराक्रमः इत्येतान् जपन् नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ते नामभिर्दिव्यैर्नते संसारिणो नरा रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायापतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकरकस राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वससा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतुर्मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानां मर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाव्यहता निशाचरचमो रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्री हनुमते स्तोत्रम् ओम अस्य श्री हनुमते स्तोत्र महामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः हनुमान देवता मम शत्रुमुख स्तंभनार्थे सर्वकार्य सिद्ध्यर्थे च जपे विनियोगः चंद्राभं चरणारविन्दयुगलं कौपेन मौञ्जीधरं नाभ्यां वैकटसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जलमथो हारावली कुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं
दिव्यांजनेयं भजे। ओम नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ते हारिणे श्री हनुमते अकस्मदागतोत्पातनाशनाय नमोऽस्तुते। सीताभियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारिन्नाञ्जनेय नमोऽस्तुते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां राम प्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तुते। राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभये अग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनाः सुधाम् अर्धसिद्धे यशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविपल्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्ने रुद्रायामित तेजसे नमः। प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्तंभनायास्मै नमः श्रीरुद्रमूर्तये। जपत्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं विभीषणकृतं स्तोत्रं यः पठेत् प्रियतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा। चरितं रघुनाथस्य सदकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं शासेतोर्धनुर्बाण पाणिं नक्तञ्चरान्तकं स्वलीलया जगत्रातुर्माविर्भूतमजं विभुं राम रक्षां पठे प्राज्ञः पापघ्निं सर्वकामदां शिरो मे राघवः पातो भाल दशरथात्मजः कौसल्येयो दृशो पातो विश्वामित्रः प्रियः श्रुति घ्राणं पातो मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातो कंठं भरतवन्दितः स्कन्धो दिव्यायुधः पातो भुजो भगने सकारमुखः करो सीतापतिः पातो हृदयं जामदग्निजित् मध्यं पातो खरध्वंसे नाभिं जाम्यवदाश्रयः सुग्रीवेशः कटे पातो शक्तिनी हनुमत्प्रभुः उरु रघुत्तमः पातो रक्षः कुलविनाशकृत् जानुनेसेतु कृत् पातो जङ्घे दशमुखान्तकः पादो विभीषणः श्रीदः पादो रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृते पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारणच्छद्मचारिणः न दृष्टुमविशस्ताक्षे रक्षितां रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैः भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कंठे धारे तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कलवीक्षाणां विरामः सकलापदां
अविरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः तरुणो रूपसम्पन्नो सुकुमारो महाबलौ पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथश्चैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षः कुलनिहन्तारौ त्रायितां नो रघुत्तमौ आत्मसज्जधनुषा वशस्पृशा वक्ष्या शुङ्गनिसङ्गसङ्गिनौ रक्षणाय मम राम लक्ष्मणा वग्रतः पदि सदैव गच्छताम् सन्नद्धः कवचे खड्गे चापबाणधरो युवा गच्छन् मनोरथो यस्माकं रामः पादु स लक्ष्मणः रामो दाशरथिः सूरो लक्ष्मणानुचरो वरे काकुत्सः पुरुषः पूर्णा कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेयपराक्रमः इत्येतान् जपन् नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ते नामभिर्दिव्यैर्नते संसारिणो नरा रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायापतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकरकस राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वससा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतुर्मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भर्जनं भवबीजानां मर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाव्यहता निशाचरचमो रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्री हनुमते स्तोत्रम् ओम अस्य श्री हनुमते स्तोत्र महामन्त्रस्य विभीषण ऋषिः अनुष्टुप् छन्दः हनुमान देवता मम शत्रुमुख स्तंभनार्थे सर्वकार्य सिद्ध्यर्थे च जपे विनियोगः चन्द्राभं चरणारविन्दयुगलं
कौपीनमोञ्जीधरम् नाभ्यां वै कटिसूत्रयुक्तवसनं यज्ञोपवीतावृतम् हस्ताभ्यामवलम्ब्य चाञ्जिलमथो हारावलीकुण्डलम् बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। ॐ नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ते हारिणे श्रीहनुमते अकस्मदागतोत्पातनाशनाय नमोऽस्तु ते। सीताभियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारिन्नाञ्जनेय नमोऽस्तु ते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तु ते। राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभये अग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनाः सुदाम् अर्धसिद्धे यशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देशविपल्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्ने रुद्रायामित तेजसे नमः। प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्तंभनायास्मै नमः श्रीरुद्रमूर्तये। जपत्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं विभीषणकृतं स्तोत्रं यः पठेत् प्रियतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारण। चरितं रघुनाथस्य सदकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं शासेतोर्धनुर्बाणपाणिं नक्तञ्चरान्तकं स्वलीलया जगत्त्रातुर्माविर्भूतमजं विभुं राम रक्षां पठे प्राज्ञः पापघ्निं सर्वकामदां शिरो मे राघवः पातो भाल दशरथात्मजः कौसल्येयो दृशो पातो विश्वामित्रः प्रियः श्रुति घ्राणं पातो मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातो कंठं भरतवन्दितः स्कन्धो दिव्यायुधः पातो भुजो भगने सकारमुखः करो सीतापतिः पातो हृदयं जामदग्निजित् मध्यं पातु खरध्वंसे नाभिं जाम्यवदाश्रयः सुग्रीवेशः कटे पातो शक्तिनी हनुमत्प्रभुः उरुरघुत्तमः पातो रक्षः कुलविनाशकृत् जानुनिषेधकृत् पातो जङ्घे दशमुखान्तकः पादो विभीषणः श्रीदः पादो रामोऽखिलं वपुः एताम्रां बलोपेतां रक्षां यः सुकृते पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारणच्छद्मचारिणः न दृष्टुमविशस्ताक्षे रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैः भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कंठे धारयेत् तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत्
अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कलवीक्षाणां विरामः सकलापदाम् अविरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः तरुणो रूपसम्पन्नो सुकुमारो महाबलौ पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तो तापसौ ब्रह्मचारिणौ पुत्रौ दशरथश्चैतो भ्रातरौ रामलक्ष्मणौ शरण्यो सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मताम् रक्षः कुलनिहन्तारौ त्रायितां नो रघुत्तमौ आत्मसज्जधनुषा विषस्पृशा वक्ष्या शुङ्गनिसङ्गसङ्गिनौ रक्षणाय मम राम लक्ष्मणा वग्रतः पदि सदैव गच्छताम् सन्नद्धः कवचे खड्गे चापबाणधरो युवा गच्छन् मनोरथो यस्माकं रामः पादु स लक्ष्मणः रामो दाशरथिः सूरो लक्ष्मणानुचरो वरे काकुत्सः पुरुषः पूर्णा कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशा पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेय पराक्रमः इत्येतान् जपन् नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ते नामभिर्दिव्यैर्नते संसारिणो नरा रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायापतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकरकस राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वससा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतुर्मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानां मर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाव्यहता निशाचरचमो रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्री हनुमते स्तोत्रम् ओम अस्य श्री हनुमते स्तोत्र महामन्त्रस्य
विभीषण ऋषिः अनुष्टुप् छन्दः हनुमान देवता मम शत्रुमुख स्तंभनार्थे सर्वकार्य सिद्ध्यर्थे च जपे विनियोगः चंद्राभं चरणारविन्दयुगलं कौपेन मौञ्जीधरं नाभ्यां वैकटसूत्रयुक्तवसनं यज्ञोपवीतावृतं हस्ताभ्यामवलम्ब्य चाञ्जलमथो हारावली कुण्डलं बिभ्रद्दीर्घशिखं प्रसन्नवदनं दिव्याञ्जनेयं भजे। ओम नमो हनुमते रुद्राय मम सर्वदुष्टजनमुखस्तंभनं कुरु कुरु मम सर्वकार्यसिद्धिं कुरु कुरु। ऐं ह्रां ह्रीं ह्रूं फट् स्वाहा। आपन्नाखिललोकार्ते हारिणे श्रीहनुमते अकस्मदागतोत्पातनाशनाय नमोऽस्तुते। सीताभियुक्त श्रीराम शोकदुःखभयापः तापत्रयस्य संहारिन्नाञ्जनेय नमोऽस्तुते। आदिव्याधि महामारी ग्रहपीडापहारिणे प्राणापहन्त्रे दैत्यानां रामप्राणात्मने नमः। संसारसागरावर्ता गतसम्भ्रान्तचेतसां शरणागतमर्त्यानां शरण्याय नमोऽस्तुते। राजद्वारे बिलद्वारे प्रवेशे भूतसङ्कुले गजसिंहमहाव्याघ्र चोरभीषणकानने महाभये अग्निसंस्थाने शत्रुसङ्गसमाश्रिते शरणागतमर्त्यानां शरण्याय नमो नमः। प्रदोषे वा प्रभाते वा ये स्मरन्त्यञ्जनाः सुधाम् अर्धसिद्धे यशः कामान् प्राप्नुवन्ति न संशयः। कारागृहे प्रयाणे च संग्रामे देश विपल्लवे ये स्मरन्ति हनुमन्तं तेषां सन्ति न आपदः। वज्रदेहाय कालाग्ने रुद्रायामित तेजसे नमः। प्लवगसैन्यानां प्राणभूतात्मने नमः। दुष्टदैत्यमहादर्प दलनाय महात्मने ब्रह्मास्तंभनायास्मै नमः श्रीरुद्रमूर्तये। जपत्वा स्तोत्रमिदं पुण्यं वसुवारं पठेन्नरः राजस्थाने सभास्थाने वादे प्राप्ते जपे ध्रुवं विभीषणकृतं स्तोत्रं यः पठेत् प्रियतो नरः सर्वापद्भ्यो विमुच्येत नात्र कार्या विचारणा।